भवन्ति अभीष्टा प्रेता प्रेता अभीष्टा भवन्ति अभीष्टा भवन्ति भवन्ति अभीष्टा अभीष्टा भवन्ति अभीष्टा इत्यभीष्टाः भवन्ति भवन्ति शतमानं भवति शतायुः पुरुषस्य तेन्द्रियः आयुष्येवेत्रिये प्रतिष्ठति। महाकाली महालक्ष्मी महासरस्वती स्वरूप कनकदुर्गा महापरदेवता अनुग्रह प्रसाद फल सिद्धिरस्तु समस्त सन्मंगलानि भवन्तु। जानकी बेटा नके अभीष्टा प्रेता प्रेता अभीष्टा भवन्ति अभीष्टा भवन्ति भवन्ति अभीष्टा अभीष्टा भवन्ति अभीष्टा इत्यभीष्टाः भवन्ति भवन्ति शतमानं भवति शतायुः पुरुषस्य तेन्द्रियः आयुष्येवेत्रिये प्रतिष्ठति। महाकाली महालक्ष्मी महासरस्वती स्वरूप कनकदुर्गा महापरदेवता अनुग्रह प्रसाद फल सिद्धिरस्तु समस्त सन्मंगलानि भवन्तु। जानकी बेटा नके सर